Yeah, thank you. That's great. Oh, Narayananji has come. Oh, this is Menon. Okay. व्यवसायात्मिका बुद्धिः व्यवसायित्मिका बुद्धिः व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन रेकेह कुरु नन्दन रेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बहुशाखा ह्यनन्ताश्च बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् बुद्धयो व्यवसायिनाम् बुद्धयो व्यवसायिनाम् व्यवसायिनाम् बुद्धयो व्यवसायिनाम् बुद्धयो व्यवसायिनाम् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन व्यवसायत्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम्. नेक्स्ट श्रीराम जी. यामिमां पुष्पितां वाचं यामिमां पुष्पितां वाचं यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः प्रवदन्त्य विपश्चितः वेदवादरताः पार्थ वेदवादरथाः पार्थ नान्यदस्तीति वादिनः नान्यदस्तीति वादिनः यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः वेदवादरथाः पार्थ नान्यदस्तीति वादिनः. नेक्स्ट सुधा जी. कामात्मानः स्वर्गपराः कामानात्मनः स्वर्गपराः कामानात्मनः कामानात्मनः. When there is a visarga, what do I do? No, kamatmana. It is not kana. Kamatmana. Manasvargaparaha. When there is a visarga in between the yes. How do I pronounce it? Listen to me. Kamatmanasvargaparaha. Little you give pressure there. That's enough. It's written as kamatmanaha. Okay. You can read it like that also. Kamatmanasvargaparaha. कामात्मानस्वर्गपराः कामात्मानस्वर्गपराः जन्म कर्म फलप्रदां
क्रिया विशेष बहुलाम क्रिया विशेष बहुलाम क्रिया विशेष बहुलाम भोगैश्वर्य गतिं प्रति भोगैश्वर्य गतिं प्रति भोगैश्वर्य गतिं प्रति कामात्मानः स्वर्गपराः कामा जन्मफलप्रदाम् कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् क्रिया विशेष बहुलाम् भोगैश्वर्य गतिं प्रति क्रिया विशेष बहुलाम् भोगैश्वर्य गतिं प्रति। नेक्स्ट वेंकटरामन जी काइंडली अनम्यूट। भोगैश्वर्य प्रसक्तानां भोगैश्वर्य प्रसक्तानां भोगैश्वर्य प्रसक्तानां तयापहृत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते भोगैश्वर्य प्रसक्तानां तयापहृत चेतसां भोगैश्वर्य प्रसक्तानां तवापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। नेक्स्ट विमला जी अनम्यूट பண்ணிக்கோங்க பண்ணிட்டேன். त्रैगुण्य विषया वेदाः त्रैगुण्य विजया वेदाः त्रैगुण्य विजया वेदाः निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्द्वन्द्वो नित्यसत्त्वस्थः निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्। नेक्स्ट विजय जी यावानर्थ उदपाने यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु
तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः सम्प्लुतोदके यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। नेक्स्ट अनंत नारायण जी। I'm ready. Yeah. कर्मण्येवाधिकारस्ते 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 मा फलेषु कदाचन मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि सङ्गोत्स्व मा ते सङ्गोऽस्त्वकर्मणि करेक्ट मा ते सङ्गोऽस्त्वकर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोत्स्वकर्मणि मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। रनटे जी ठीक है। योगस्तः कुरु कर्माणि कुरु कर्मणि योगस्तः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय संगं त्यक्त्वा धनञ्जय संगं त्यक्त्वा धनञ्जय सिद्धयः सिद्ध्यो समो भूत्वा सिद्ध्यः सिद्ध्यो समो भूत्वा सिद्ध्यो समो भूत्वा सिद्ध्यः सिद्ध्यो समो भूत्वा समत्वं योग उच्यते समत्वं योग उच्यते समत्वं योग उच्यते योगस्तः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय योगस्तः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। Yes. सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। नेक्स्ट विद्या परशुराम जी। दूरेण ह्यवरं कर्म दूरेण ह्यवरं कर्म दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धियोगात् धनञ्जय बुद्धियोगात् धनञ्जय योगात् धनञ्जय you have to say धनञ्जय बुद्धियोगात् धनञ्जय
बुद्धियोगा धनंजय बुद्धियोगा धनंजय बुद्धौ शरणमन्विच्छ बुद्धौ शरणमन्विच्छ बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः कृपणाफलहेतवः कृपणाफलहेतवः दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय दूरेण ह्यवरं कर्म बुद्धियोगा धनंजय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः नेक्स्ट रवि जी बुद्धियुक्तो जहातीह बुद्धियुक्तो जहाती है बुद्धियुक्तो जहाती है उभे सुकृत दुष्कृते उभे सुकृत दुष्कृते उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व तस्माद्योगाय युज्यस्व तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् योगः कर्मसु कौशलम् योगः कर्मसु कौशलम् बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते बुद्धियोगो जहाती है बुद्धियुक्तो जहाती है उभय उभय सुकृत दुष्कृते उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्. So now we'll stop at 50. We'll start from chapter 2. Starting. Each one of you will read 3 slokas. I'll start with Ravi ji only. Okay. Chapter 2. Shri Paramatmane. Om Shri Paramatmane. Sir, you have to unmute yourself. Om Shri Paramatmane Namaha. अथ द्वितीयोऽध्यायः. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदन. श्रीभगवान् उवाच कुतस्वाकश्मलमिदं विषमे समुपस्थितम् अनार्य जुष्टम् अस्वर्गम् अकीर्तिकरमर्जुन. क्लैब्यं मास्म गमः पार्थ नैतत्त्वय्युपपद्यते. क्षुद्रं हृदय दौर्बल्यं त्यक्तौ उत्तिष्ठ परन्तप. Read it again. क्षुद्रं हृदय दौर्बल्यं त्यक्तौ उत्तिष्ठ परन्तप. क्षुद्रं हृदय दौर्बल्यं त्यक्त्वा उत्तिष्ठ परन्तप.
त्वत्तोत्तिष्ठ परन्तप। Next, Sri Ram ji. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वा तकामान् सुगुरूनिहैव भुञ्जीय भोगान् रुधिरः प्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जीविषामः एव स्थिताः प्रमुखे धातराष्ट्राः। Good. நல்லா படிக்கிறேன். Next, Sudha ji. कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मः सम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्याद् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा वृषीकेशं गुडाकेशः परं तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। Good. Next, Ananta Venkatraman ji. न तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन् अशोच्यानन्वशोचस्त्वम् अशोच्यानन्वशोचस्त्वम् प्रज्ञवादांश भाषसे कदासून कदांशूंश्च नानुशोचन्ति पण्डिताः न त्वेवाकं जादुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। Good. Next, Vimala ji. देगिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देगान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां तितिक्षस्व भारत यं हि न व्यतनन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं वगा தீரம் தான். அப்படியா? சகா கிடையாதோ? அல்ல விசர்க்கம் போட்டு வச்சேனே. சரி. சமதுக்க சுகம் தீரம் சோமிருதத்வாய கல்பதே. Very good, very good. Ananta Narayanan ji. Anant.
Yeah, I'm there. नाशतो विद्यते भावः भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि अविनाशितु तद्विद्धि अविनाशितु अविनाशितु तद्विद्धि येन सर्वमिदं सतं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्योक्ता शरीरिणः अन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहा नित्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्य माद्युत्यस्व भारत तस्माद्युध्यस्व भारत. Can you read the last one again? अन्तवन्त इमे देहा नित्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत तस्माद्युध्यस्व भारत. Okay, next Vidya Parshuram ji. Come on, unmute yourself. Yeah. The tune for this one is different, right? And can you? No, the 19th is. Oh, yeah. 20th changes, tune changes for 20th. Ya enam veti hantaram yaschainam manyate hatam ubhau tauna vijanitaha nayam hanti nahanyate न जायते म्रियते वा कदाचित् जायते म्रियते वा कदाचित् न जायते म्रियते वा कदाचित् भुक्त्वा भविता वा न भूयः. Repeat after me. नायं भूत्वा भविता वा न भूयः. नायं भूत्वा भविता वा न भूयः. अजो नित्यः शाश्वतोऽयं पुराणः. अजो नित्यः शाश्वतोऽयं पुराणः. न हन्यते हन्यमाने शरीरे. न हन्यते हन्यमाने शरीरे. Can you repeat it on your own? न जायते म्रियते वा कदाचिन्न. कदाचित्. It is only कदाचित् भूत्वा भविता वा. नायं Oh, there's nayam. Okay, that's what. Kadachit. कदाचित् नायं भूत्वा भविता वा न भूयः. अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे.
वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घायति खं घातयति हन्तिकं Can you read कं it? घातयति हन्तिकम्. Okay. Next, Vijay ji. या वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्दन्ति शस्त्राणि. Sorry. नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदोऽयम् अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यसर्वगतस्ताणुः अचलोऽयं सनातनः. Good. Next, Renate ji. अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मदेवं विदित्वैनं ननु शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मान्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो ध्रुवं जन्मामृतस्य च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि. Good. Next again, Ravi ji. अव्यक्तादीनि भूतानि व्यक्त मध्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेविना देवना तत्र का परिदेवना Can you? Yes, next one. Yeah. आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्य आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्याप्येनं वेदनाच्चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि. Good. Next, Shri Ram ji. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादियुद्धाच्चेयोन्यत् क्षत्रियस्य न विद्यते यद्धृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्
अत चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. Good, very good. Next, Sudhaji. अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्. Good. Next, Venkatraman. Baby Venkatraman. खतो वा प्राप्स्यसि स्वर्गं जित्वा वा पोष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः समदुःखे समे कृत्वा लाभौ जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि. एषा ते पिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रकाश्यसि. Next, Anant ji. नेहाविक्तं न शोष्ति नेहाभिक्रमनाशोऽस्ति नेहाविक्रमनाशोऽस्ति प्रत्यावायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायास्तिका बुद्धिः एके कुरु नन्दन बहुशाः ह्यनन्ताश्च बुद्धयो व्यवसायिना यामिमां पुष्टितां वाचं प्रवदन्त्यविपश्चित वेदवादरधा पार्थ नान्यदस्ति दिवादिनः. Good. Next, Vidya Parashurami. Oh, sorry, I haven't caught up with this, so I am not fluent. Okay, that's okay. I'll tell. Vimala madam, Vimala ji, can you? कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पकृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो
निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्. So next, Vijayji. Yeah. Yeah. Your video is not coming. Yeah, the slight net problem is there. Anyway, It's I'll okay. try it. Yeah. Okay. This is 46. Yavanartha udapane sarvata samplutodake tavan sarveshu vedeshu brahmanasya vijanatah karmanyevadikaraste ma phaleshu kadachana ma karma phala heturbuhu ma te sangostva karmani yogastha kuru karmani sangatyaktva dhananjaya Sangam tyaktva dhananjaya siddhya siddhyo samo siddhyo samo bhutva samatvam yoga uchyate. Next, it is Aishwarya Shekhar. You have just, can you read, or were you there from the beginning? She just joined. She has just joined. Okay, then Renate ji, I think you didn't read. Renate ji, can you read the 49 and 50? Surena hya parim karma uthiyukathan anjaya uttau sharanam vicha kripana palahetavaha uthiyukto jahatiha ubhe sukritadush Ubhe sukrita dushkrite. Sukrita dushkrite. Dushkrite. Sorry. That's okay. Sukrata dushkrite. Tasmad yogaya yukyasva yoga karma sukoshalam. Okay. Apologies. I'll do the from 41 to 50. We'll do it once again. Okay. We'll all chant together. If anybody is finding difficult, you put your hand. I will repeat that sloka again. From 41, I am reading. Vyavasayatmika buddhihi ekeha kuru nandana bahushakahyanantascha buddhayo vyavasayinam yamimam pushpitam vacham pravadantya vipaschitah vedavadarataः partha nanyadastiti vadinah कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृत चेतसाम् व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः
कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोत्स्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगा कर्मसु कौशलम्. It's okay? You all could read? Yes. Now we'll go to the next 51. Ravi ji, you can unmute and repeat after me. Karmajam buddhiyukta hi. कर्मजं बुद्धियुक्ता हि कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः फलं त्यक्त्वा मनीषिणः फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः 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 पदं गच्छन्त्यनामयम् पदं गच्छन्त्यनामयम् पदं गच्छन्तनामयम् पदं गच्छन्तनामयम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् पदं गच्छन्त्यनामयम्. Okay, next, Sridhamji. यदा ते मोहकलिलं यथा ते मोहकलिलं यथा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति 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 तदा गन्तासि निर्वेदम् तदा गन्तासि निर्वेदम् तदा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रोतव्यस्य श्रुतस्य च श्रोतव्यस्य श्रुतस्य च यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति यथा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च तथा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च. नेक्स्ट सुधाजी. श्रुति विप्रतिपन्ना ते श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला
यदा स्थास्यति निश्चला यदा स्थास्यति निश्चला समाधावचला बुद्धिः समाधावचला बुद्धिः समाधावचला बुद्धिः तदा योगमवाप्स्यसि तदा योगमवाप्स्यसि तदा योगमवाप्स्यसि श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि समाधावचला बुद्धिः तदा योगमवाप्स्यसि। नेक्स्ट वेंकटरामन जी। अर्जुन उवाच अर्जुन उवाच स्थितप्रज्ञस्य का भाषा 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 समाधिस्तस्य केशव समाधिस्तस्य केशव समाधिस्तस्य केशव स्थितधि किं प्रभाषेत स्थितधि किं प्रभाषेत स्थितधि किं प्रभाषेत किमासीत व्रजेत किम् किमासीत व्रजेत किम् किमासीत व्रजेत किम् स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किम् स्थितधि किं प्रभाषेत किमासीत व्रजेत किम्। अनंत नारायण जी। श्री भगवानुवाच श्री भगवानुवाच प्रजहाति यदा कामान् प्रजहाति यदा कामा प्रजहाति यदा कामा सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः मना आत्मन्येवात्मना आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञश्च दोष्यते स्थितप्रज्ञश्च दोष्यते प्रज्ञस्तदोच्यते स्थितप्रज्ञस्तदोष्यते उच्यते दोष्यते दोष्यते दोच्यते शवरदम् स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञश्च दोष्यते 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 दोच्यते स्थितप्रज्ञश्च दोष्यते प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् प्रजहाति यदा कामा सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः
स्थितप्रज्ञस्तदोच्यते आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दोच्यते दोच्यते स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञस्तदोच्यते वेरी गुड नेक्स्ट विद्या परशुराम जी यः सर्वत्रानभिस्नेहः Yes, सर्वत्राण You left out one. Oh, sorry. दुःखे Every time I'm missing out. Thank you, Shriram ji. दुःखेष्वनुद्विग्नमनाः दुःखेष्वनुद्विग्नमनाः दुःखेष्वनुमि दुःखेष्वनुद्विग्नमनाः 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 सुखेषु विगतस्पृहः सुखेषु विगतस्पृहः सुखेषु विगतस्पृहः वीतरागभयक्रोधः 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 स्थितधीर्मुनिरुच्यते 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 दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते गुड नेक्स्ट विमला जी यः सर्वत्रानभिस्नेहः विमला जी நீங்க அன்மியூட் विमला जी अनम्यूट பண்ணனும் அன்மியூட் பண்ணுங்க सर्वत्रानभिस्नेहः திரும்பி சொல்லுங்க सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभम् तत्प्राप्य शुभाशुभम् तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता यः सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभम् यत्सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता नेक्स्ट विजय यदा संहरते चायं यदा संहरते चायं यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः कूर्मोऽङ्गानीव सर्वशः
कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः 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 तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता. Good. Next, Ranate ji. Ranate madam. विषया विनिवर्तन्ते विषयाभिनिवर्त्यन्ते विषयाभिनिवर्तन्ते निराहारस्य देहिनः निराहारस्य देहिनः निराहारस्य देहिनः again निराहारस्य देहिनः okay रसवर्जं रसोप्यस्य Sorry, I lost you there. That's okay. Now say again. We're on the second half of the first line. निराहारस्य देहिनः निराहारस्य देहिनः निराहारस्य देहिनः रसवर्जं रसोप्यस्य रसवर्जं रसोप्यस्य रसवर्जं रसोप्यस्य रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते परं दृष्ट्वा निवर्तते परं दृष्ट्वा निवर्तते विषया विनिवर्तन्ते निराहारस्य देहिनः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते. Uma ji, can you unmute yourself and repeat after me? Is Uma Balram available? Yes. यततो ह्यपि कौन्तेय यततो ह्यपि कौन्तेय यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः पुरुषस्य विपश्चितः पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि इन्द्रियाणि प्रमाथीनि इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः इन्द्रियाणि प्रमाथीनि
हरन्ति प्रसभं मनः. Next. Aishwarya, can you repeat? Can you unmute yourself and repeat? Aishwarya, Shekhar. Okay. Now we'll, I think she's not available. We'll stop at 60. We'll read from 51. Together we'll read. Okay. Karmajam buddhi yukta hi phalam tyaktva manishinah janma bandha vinirmuktaha padam gacchantya namayam yada te moha kalilam buddhirvyatitarishyati tada gantasi nirvedam shrotavyasya shrutasya cha shruti vipratipannate yada sthasyati nischala samadhavachala buddhi tada yogamavapsyasi. Arjuna uvacha stita pragyasya ka bhasha samadhistasya keshava stitadi kim prabhasheta kimasita vrajeta kim. Shri Bhagavanu vacha prajahati yada kaman sarvan parthamanogatan atman yevatmana tushtaha stita pragyastadochyate dukkeshvanudvignamanaha sukheshu vigataspruhaha vitaraga bhaya krodha stitadhirmuniruchyate yasarvatra nabhisneha tat prapya shubhashubham nabhinandati nadveshti tasya prajna pratisthita yada samharate chayam kurmongani vasarvashah indriyani indriyartebhyah tasya prajna pratisthita vishaya vinivartante niraharasya dehinah rasavarjam rasopyasya param drishtva nivartate yatato hyapi kaunteya purushasya vipaschitah indriyani pramadhini haranti prasabham manah. So today we have done 20 shlokas. So we have got another 20 minutes more. Yes? So do 5 more, I think. 5 more. Areva, I am so happy. Shall we? Yes, ma'am. Okay. 4 kuda irkalam. So 60 to 65. 65. Yes, done. So first, Raviji, unmute yourself. Because I think this chapter is quite easy. It is not having so many tongue twisters, right? You are all finding it easy, I think. No, we are getting used to the language. Oh, that's also, yeah, that's also true. Okay. Tani sarvani samyamya
तानि सर्वाणि संयम्य तानि सर्वाणि संयम्य युक्त आसीत मत्परः युक्त आसीत मत्परः युक्तमासीत मत्परः वशे हि यस्येन्द्रियाणि वसे हि वसे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता तानि सर्वाणि संयम्य युक्त आसीत मत्परः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। गुड नेक्स्ट श्रीराम जी ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संघस्तेषुपजायते संघस्तेषुपजायते संगत्संजायते कामः संघात् संघायते कामः संघात् संघायते कामः कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते ध्यायतो विषयान् पुंसः संगस्तेषुपजायते ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते संघात् संजायते कामः कामात् क्रोधोऽभिजायते। नेक्स्ट सुधा जी क्रोधात् भवति सम्मोहः क्रोधाद् भवति सम्मोहः क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः स्मृतिभ्रंशात् बुद्धिनाशः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। गुड नेक्स्ट वेंकटरामन जी
रागद्वेषवियुक्तैस्तु रागद्वेषवियुक्तस्तु रागद्वेषवियुक्तस्तु वियुक्तैस्तु वियुक्तैस्तु yes रागद्वेषवियुक्तैस्तु रागद्वेषयुक्तैस्तु विषयानिन्द्रियैश्चरन् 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 आत्मवश्यैर्विधेयात्मा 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 प्रसादमधिगच्छति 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 रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेषवियुक्तस्तु वियुक्तैस्तु युक्तैस्तु युक्तैस्तु रागद्वेषवियुक्तस्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति नेक्स्ट अनंतनारायण जी प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां हानिरस्योपजायते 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 प्रसन्नचेतसो ह्याशुः प्रसन्नचेतसो ह्याशुः प्रसन्नचेतसो ह्याशु प्रसन्नचेतसे ह्याशु प्रसन्नचेतसो ह्याशुः प्रसन्नचेतसो ह्याशु प्रसन्नचेतसे ह्योया प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते बुद्धिपर्यविशस्यते वतिष्ठते प्रतिष्ठते बुद्धिर्पर्यवतिष्ठते say it again प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां हानिरस्योपजायते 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 प्रसन्नचेतसो ह्याशुः प्रसन्नचेतसो ह्याशुः प्रसन्नचेतसो ह्याशुः बुद्धिपर्यवतिष्ठते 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 so 65 done okay நமஸ்காரம் ஒரு சின்ன கிளாரிஃபிகேஷன் இந்த பிரசன்ன சேதசோ ஹ்யாஷுஹுன்னு இருக்கு இல்லையா உங்களுக்கு புக்ல கரெக்ஷன் கொடுத்துக்க அந்த விசர்கா கிடையாதுன்னு அது அதாவது நீங்க டோட்டலா சேர்ந்து பாராயணம் பண்ற போது you can read but இப்ப பிரிச்சு சொல்லி கொடுக்கறச்சே you need to have இருக்கா அந்த விசர்கா இருக்கா ஆமா இருக்கு ஓகே prasanna chetaso hyashuhu there is a break visarg is there okay so what is the time now let me see 11:52 yeah so what would you all like to do read the last 10 slokas together
Yeah, read the last sentence. Yes. That's fine. From 55 to 65, right? Shri Bhagavan Uvacha. Shri Bhagavan. No, I will read. You all read together. We'll read together, okay? Prajahati yada kaman sarvan parthamanogatan atman yevatmana tushtaha sita prajnastadochyate dukkeshvanudvignamanaha sukeshu vigatasprihah वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशुः बुद्धिः पर्यवतिष्ठते. Okay, today we have done around 25 shlokas, is not? So 57. Shall I say the concluding prayers? Anybody wants to say anything? All happy? Good, we made good progress today. Yeah, because I just want to finish chapter 2 so that if Dr. Jay Kumar takes up, he can give the gist of first 2 chapters with a little introduction to what is Bhagavad Gita. Okay? So I'll say the concluding prayers. Om Purnamada
पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। श्री गुरुभ्यो नमः। हरिः ओम्। धन्यवाद। थैंक यू। धन्यवाद महाजी। Vijay, you have recorded? Yes, yes. Okay, thank you. Sorry, धन्यवाद।